त्रिंशत्सर्गः शरद्वर्णनं। गुहां प्रविष्टे सुग्रीवे विमुक्ते गगने घनैः वर्षरात्रोषितो रामः कामशोकाभिपीडितः पाण्डरं गगनं दृष्ट्वा विमलं चन्द्रमण्डलं शारदीं रजनीं चैव दृष्ट्वा ज्योत्स्नानुलेपनां कामवृत्तञ्च सुग्रीवन्नष्टा च जनकात्मजां बद्ध्वा कालमतीतञ्च मुमोह परमातुरः स तु संज्ञामुपागम्य मुहूर्तान्मतिमान् पुनः मनस्थामपि वैदेहीं चिन्तयामास राघवः आसीनः पर्वतस्याग्रे हेमधातुविभूषिते शारदं गगनं दृष्ट्वा जगाम मनसा प्रियां दृष्ट्वा च विमलं व्योम गतविद्युद्भलाहकं सारसारावसङ्घुष्टं विललापार्तया गिरा सारसारासन्नादैः सारसारावनादिनी याश्रमे रमते बाला साद्यमे रमते कथं पुष्पितांश्चासनान् दृष्ट्वा काञ्चनानिव निर्मलान् कथं सा रमते बाला पश्यन्ती मामपश्यति या पुरा कलहंसानां स्वरेण कलभाषिणी बुध्यते चारु सर्वाङ्गी साद्यमे बुध्यते कथं निस्वनं चक्रवाकाणां निशम्य सहचारिणां पुण्डरीकविशालाक्षी कथमेषा भविष्यति सरांसि सरितो वापि काननानि वनानि च तां विना मगशावाक्षीं चरन्नाद्य सुखं लभे आभीतां मद्वियोगाच्च सौकुमार्याच्च भामिनीं सुदूरं पीडयेत् कामः शरद्गुणनिरन्तरः एवमादीनरश्रेष्ठो विललापनृपात्मजः विहङ्ग इव सारङ्गः सलिलं त्रिदशेश्वरात् ततश्चञ्चूर्य रम्येषु फलार्थी गिरिसानुषो ददर्श पर्युपावृत्तो लक्ष्मीवान् लक्ष्मणोऽग्रजं त्वञ्चिन्तया दुस्सहाया परीतं विसंज्ञमेकं विजने मनस्वी भ्रातुर्विषादात् परितापदीनः समीक्ष सौमित्रिः उवाच रामं किमार्यकामस्य वशङ्गतेन किमात्मपौरुष्यपराभवेन अयं ह्रिया संह्रियते समाधिः किमत्र योगेन निवर्ततेन क्रियाभियोगं मनसः प्रसादं समाधियोगानुगतं च कालं सहायसामर्थ्यमदीनसत्त्वा स्वकर्महेतुं च कुरुष्व हेतुं न जानकी मानववंशनाथ त्वया सनाथ सुलभा परेण न चाग्निचूडां ज्वलितामुपेत्य न दक्ष्यते वीरवरार्ह कश्चित् सलक्ष्मणं लक्ष्मणमप्रधृष्यं स्वभावजं माख्यमुवाच रामः हितं च पथ्यं च नयप्रसक्तं ससामधर्मार्थसमाहितं च निस्संशयं कार्यमवेक्षितव्यं क्रियाविशेषो ह्यनुवर्तितव्यः ननु प्रवृत्तस्य दुरासदस्य कुमारकार्यस्य फलं न चिन्त्याम् अद्य पद्मपलाशाक्षी मैथिलीमनुचिन्तयन् उवाच लक्ष्मणं राम मुखेन परिशुश्रुता तर्पयित्वा सहस्राक्षः सलिलेन वसुन्धरां निर्वर्तयित्वा सन्यानी कृतिकर्मा व्यवस्थितः स्निग्धगम्भीरनिर्घोषाः शैलद्रुमपुरोगमाः विसृज्य सलिलं मेघाः परिश्रान्ता नृपात्मजा नीलोत्पलदलश्यामाश्यामी कृत्वा दिशो दश विमदा इव मातङ्गाः शान्तवेगाः पयोधराः जलगर्भा महावेगाः कुटकार्जुनगन्थिनः चरित्वा विरताः सौम्या वृष्टिवाताः समुद्यताः घनानां वारणानां च मयूराणां च लक्ष्मणा नादः प्रस्रवणानां च प्रशान्तः सहसानघः अभिवृष्टा महामेघैर्निर्मलाश्चित्रसानवः अनुलिप्ता इवाभान्ति गिरयश्चन्द्ररश्मिभिः शाखासु सप्तच्छदपादपानां प्रभासु तारार्कनिशाकराणां लीलासु चैवोत्तमवारणानां श्रियं विभज्याद्य शरत्प्रवृत्ता सम्प्रत्यनेकाश्रयचित्रशोभा लक्ष्मीः शरत्कालगुणोपनीता सूर्याग्रहस्तप्रतिचोदितेषु पद्माकरेष्वभ्यधिकं विभाति सप्तच्छदानां कुसुमोपगन्धी षट्पादवृन्दैरनुगीयमानः मत्तद्विपानां पवनोऽनुसारी दर्पं मनेष्वभ्यधिकं करोति अभ्यागतैश्चारुविशालपक्षैः स्मरप्रियैः पद्मरजोऽवकीर्णैः महानदीनां पुलिनोपयातैः क्रीडन्ति हंसाः सह चक्रवाकैः मदप्रगल्भेषु च वारणेषु गवां समूहेषु च दर्पितेषु प्रसन्नतोयासु च निम्नगासु विभाति लक्ष्मीर्बहुधा विभक्ता नभः समीक्ष्याम्बुधरैर्विमुक्तं विमुक्तबर्हाभरणावनेषु प्रिया स्वसक्ता विनिवृत्तशोभा गतोत्सवाध्यानपरामयूराः मनोज्ञगन्धैः प्रियकैरनल्पैः पुष्पातिभारावनताग्रशाखैः सुवर्णगौरैर्नयनाभिरामैरुद्योतितानीव वनान्तराणि प्रियान्वितानां नलिनीप्रियाणां वने रतानां कुसुमोद्धतानां मदोत्कटानां मदलालसानां गजोत्तमानां गतयोद्यमन्दाः व्यभ्रं नभः शस्त्रविधौतवर्णं कृशप्रवाहाणि नदीजलानि
कल्हारशीताः पवनाः प्रवान्ति तमो विमुक्ताश्शतदिशः प्रकाशाः सूर्यातपक्रामण षष्टपङ्का भूमिश्चिरोद्धाटितसान्द्ररेणुः अन्योन्यवैरेण समायुतानामुद्योगकालोद्यनराधिपानां शरद्गुणाप्यायितरूपशोभाः प्रहर्षिताः पांसो समुक्षिताङ्गाः मदोत्कटाः सम्प्रति युद्धलुब्धा वृषागवां मध्यगता नदन्ति समन्मथास्त्रिवरतरानुरागाः कुलान्विता मन्दगतिं करिण्यः मदान्वितं सम्परिवार्य यान्तं मनेषु भर्तारमनुप्रयान्ति त्यक्त्वा वराण्यात्मविभूषणानि बर्हाणि तीरोपगता नदीनां निर्भत्स्यमाना इव सारसौघैः प्रयान्ति दीना विमदा मयूराः वित्रास्य कारण्डवचक्रवाकान्महारवैर्भिन्नकटा गजेन्द्राः सरस्वबद्धाम्बुजभूषणेषु विक्षोभ्य विक्षोभ्य जलं पिबन्ति व्यपेतपङ्कासु सुबालुकासु प्रसन्नतोयासु सुगोलकासु ससारसारावनिनादितासु नदीषु षट्टा निपतन्ति हंसाः नदीवनप्रस्रवणोदकानामतिप्रवृद्धा नीलबर्हिणानां प्लवङ्गमानां च गतोत्सवानां धृतं रवाः सम्प्रति सम्प्रनष्टाः अनेकवर्णाः सुविनष्टकाया नवोदितेष्वम्बुधरेषु नष्टाः क्षुधार्तिता घोरविषाबिलेभ्यश्चिरोषिता विप्रसरन्ति सर्पाः चञ्चश्चन्द्रकरस्पर्श हर्षोन्मीलिततारका अहो रागवती सन्ध्या जहाति स्वयमम्बरं दर्शयन्ती शरन्नद्यः पुलिनानि शनैः शनैः नवसङ्गमसव्रीडा जगनानीव योषितः रात्रिः शशाङ्कोदितसौम्यवक्त्रा तारागणोन्मीलितचारुनेत्रा ज्योत्स्नां शुकप्रावरणा विभाति नारीव शुक्लां शुकसंवृताङ्गी विपक्वशालिप्रसवनानि भुक्ता प्रहर्षिता सारसचारुपङ्क्तिः नभः समाक्रामति शीघ्रवेगा वाचावधूता ग्रतिथेवमाला सुप्तैकहंसं कमुदैरुपेतं महार्हदं स्थं सलिलं विभाति घनैर्विमुक्तं निशिपूर्णचन्द्रं तारागणाकीर्णमिवान्तरिक्षम् प्रकीर्णहंसाकुलमेखलानां प्रबुद्धपद्मोत्पलमालिनीनां व्याप्युक्तमानामधिकाद्यलक्ष्मीर्वराङ्गनानामिव भूषितानां वेणुस्वनव्यञ्जिततूर्यमिश्रः प्रत्यूषकालानिलसम्प्रवृद्धः सम्मूर्च्छितो गह्वरगोवृषाणामन्योन्यमापूरयतीव शब्दः नवैर्नदीनां कुसुमप्रवासैः व्याधूयमानैः मृदुमारुतेन धौतामलक्ष्मौमापकप्रकाशैः कूलानिकाशैरुपशोभितानि वनप्रचण्डा मधुना पशौण्ढाः प्रियान्विताः षट्चरणाः प्रहृष्टाः वनेषु मत्ताः पवनानुयन्तां कुर्वन्ति पद्मासनरेणुगौराः जलं प्रसन्नं कुमुदं प्रहासं क्रौञ्चस्वनः शालिवनं विपक्वं मधुश्च वायुर्विमलश्च चन्द्रः शंसन्ति वर्षव्यापनीतकालं मीनोपसन्दर्शितमेखलानां नदीवधूनां गतयोद्यमन्दाः कान्तोपभुक्ता लासगामिनीनां प्रभातकालेष्विव कामिनीनां सचक्रवाकानि सशैवलानि काशैर्दकूलैरिव संवृतानि सपत्रलेखानि सरोचनानि वधूमुखानीव नदीमुखानि प्रफुल्लबाणासनचित्तितेषु प्रहृष्टषट्पादनिकूजितेषु गृहीतचापोद्यतचण्डदण्डः प्रचण्डचारोद्यवनेषु कामः लोकं सुवृष्ट्या परितोषयित्वा नदीस्तटाकानि च पूरयित्वा निष्पन्नसस्यां वसुधां च कृत्वा त्यक्त्वा नभस्तोयधराः प्रनष्टाः प्रसन्नसलिलाः सौम्या कुररीर्भिर्विनादिताः चक्रवाकगणाकीर्णा विभान्ति सलिलाशयाः आसनाः सप्तपर्णाश्च कोविदाराश्च पुष्पिताः दृश्यन्ते बन्धुजीवाश्च श्यामाश्च गिरिसानुषो हंससारसचक्राह्वैः कुररैश्च समन्ततः पुलिनान्यवकीर्णानि नदीनां वश्यलक्ष्मण अन्योन्यं बद्धवैराणां जिगीषूणां नृपात्मजा उद्योगसमयः सौम्या पार्थिवानामुपस्थितः इयं सा प्रथमा यात्रा पार्थिवानां नृपात्मजा न च पश्यामि सुग्रीवमुद्योगं वा तथाविधं चत्वारो वार्षिका मासा गता वर्षशतोपमाः मम शोकाभिभूतस्य सौम्यसीतामपश्यतः चक्रवाकीव भर्तारं पृष्ठतोऽनुगतावनं विषमं दण्डकारण्यमुद्यानमिव याङ्गना प्रियाविहीने दुःखार्थे ऋतराज्यविवासिते
कृपान्न कुरुते राजा सुग्रीवो मयि लक्ष्मण अनाथो हृतराज्योऽयं रावणेन च धर्षितः दीनो दूरग्रहः कामी मां चैव शरणं गतः इत्येतैः कारणैः सौम्य सुग्रीवस्य दुरात्मनः अहं वानरराजस्य परिभूतः परन्तप सकालं परिसङ्ख्याया सीतायाः परिमार्गेण कृतार्थः समयं कृत्वा दुर्मतिर्नावबुध्यते स किष्किन्धां प्रविश्य त्वं ब्रूहि वानरपुङ्गवं मूर्खं ग्राम्यसुखे सक्तं सुग्रीवं वचनान् मम अर्थितानाम् उपपन्नानां पूर्वं चाप्युपकारिणाम् आशां संश्रुत्य यो हन्ति स लोके पुरुषार्थमः शुभं वा यदि वा पापं यो हि वाक्यमुदीरितं सत्येन परिगृह्णाति स वीरः पुरुषोत्तमः कृतार्थाय कृतार्थानां मित्राणान्न भवन्ति ये तान् मृतानपि क्रव्याद्याः कृतघ्नान्नोपभुञ्जते नूनं काञ्चन पृष्ठस्य विकृष्टस्य मयारणे द्रष्टुमिच्छति चापस्य रूपं मित्युत्कणोपमं घोरं ज्यातलनिर्घोषं क्रुद्धस्य मम संयुगे निर्घोषमिव वज्रस्य पुनः संश्रोतुमिच्छति काममेवं गतेऽप्यस्य परिज्ञाते पराक्रमे त्वत्सहायस्य मे वीर न चिन्ता स्यान्नृपात्मज यदर्थमयमारम्भः कृतः परपुरञ्जय समयं नाभिजानाति कृतार्थप्लवगेश्वर वर्षासमय कालन्तु प्रतिज्ञाय हरीश्वर व्यतीतांश्चतुरो मासान् विहरन्नावबुध्यते सामात्यपरिषत्क्रीडं पानमेवोपसेवते शोकदीनेषु नास्मासु सुग्रीवः कुरुते दयाम् उच्यतां गच्छ सुग्रीवः त्वया वत्स महाबला माम रोषस्व यद्रूपं ब्रूयाश्चैनमिदं वचः न च सङ्कुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीव मा वाली पथमन्वगाः एक एव रणे वाली शरेण निहतो मया त्वान्तु सत्यादतिक्रान्तं हनिष्यामि सबान्धवं तदेवं विहिते कार्ये यद्धितं पुरुषर्षभ तत्तद्ब्रूहि नरश्रेष्ठ त्वरकालव्यतिक्रमः कुरुष्व सत्यं मयि वा नरेश्वर प्रतिश्रुतं धर्ममवेक्ष्य शाश्वतं मा वालिनं प्रेत्य गतोऽयमक्षयं त्वमद्य पश्येर्मम चोदितैश्चरैः सपूर्वजं तीव्रविवृद्धकोपं लालप्यमानं प्रसमीक्षदीनं चकार तीव्रां मतिमुग्रतेजा हरीश्वरी मानववंशनाथः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे शरद्वर्णनन्नाम 30 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।